जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्रीरामचंद्र परब्रह्मणे नमः। सर्ग 28 श्लोक नंबर 1। अथ अष्टाविंशः सर्गः। सा राक्षसेन्द्रस्य वचो निशम्य तद्रावणस्य प्रियमप्रियाता सीता वितत्रास यथा वनान्ते सिंहाभिपन्ना गजराजकन्या सा राक्षसी मध्यगता च भीरुः वाग्भिर्भृशं रावणतर्जिता च कान्तारमध्ये विजने विसृष्टा बालेव कन्या विललापसीता सत्यं वतेदं प्रवदन्ति लोके नाकालमृत्युर्भवतीति सन्तः यत्राहमेवं परिभत्स्यमाना जीवामि यस्मात् क्षणमप्यपुण्या सुखाद्विहीनं बहु दुःखपूर्णम् इदं तु नूनं हृदयं स्थिरं मे विदीर्यते यन्न सहस्रधाद्य वज्राहतं शृङ्गमिवाचलस्य नैवास्ति नूनं मम दोषमत्र वध्याहमस्या प्रियदर्शनस्य भावं न चास्याहमनुप्रदातुम् अलं द्विजो मन्त्रमिवाद्विजाय तस्मिन्न नागच्छति लोकनाथे गर्भस्थजन्तोरिव शल्यकृन्तः नूनं ममाङ्गान्यचिरादनार्यः शस्त्रैश्चितैश्छेत्स्यति राक्षसेन्द्रः दुःखं पतेदं ननु दुःखितायाः मासौ चिरायाभिगमिष्यतो द्वौ बद्धस्य वध्यस्य यथा निशान्ति राजोपरोधादिव तस्करस्य हा रामः लक्ष्मणः सुमित्रे हा राममातस्तः मे जनन्यः येषा विपद्यां यहमल्पभाग्या महानवेनौरिव मूढवाता तरस्विनौ धारयता मृगस्य सत्त्वेन रूपं मनुजेन्द्रपुत्रौ नूनं विशस्तौ मम कारणात्तौ सिंहर्षभौ द्वाविववैद्युतेन नूनं सकालो मृगरूपधारी मामल्पभाग्यां लुलुभे तदानीं यत्रार्यपुत्रो विससर्ज मूढा रामानुजं लक्ष्मणपूर्वजं च हा राम सत्यव्रतदीर्घबाहः हा पूर्णचन्द्रप्रतिमानवक्त्र आजीवलोकस्य हितः प्रियश्च वध्यां न मां वेत्सि हि राक्षसानाम् अनन्यदेवत्वमियं क्षमा च भूमौ च शय्या नियमश्च धर्मे पतिव्रता त्वं विफलं ममेदं कृतं कृतघ्नेष्विव मानुषाणां मोघो हि धर्मश्चरितो मयायं तथैकपत्नीत्वमिदं निरर्थम् या त्वां न पश्यामि कृशा विवर्णा हीना त्वया सङ्गमने निराशा पितुर्निदेशं नियमेन कृत्वा वनान्निवृत्तश्चरितव्रतश्च स्त्रीभिस्तु मन्ये विपुलेक्षणाभिः संरंस्यसे वीतभयः कृतार्थः अहं तु राम त्वयि जातकामा चिरं विनाशाय निबद्धभावा मोघं चरित्वाथ तपोव्रतं च त्यक्ष्यामि धिक्जीवितमल्पभाग्याम् सञ्जीवितं क्षिप्रमहं त्यजेयं विषेण शस्त्रेण शितेन वापि विषस्य दाता न तु मेऽस्ति कश्चित् शस्त्रस्य वा वेश्मनि राक्षसस्य शोकाभितप्ता बहुधा विचिन्त्य सीताथ वेणुग्रथनं गृहीत्वा उद्बध्य वेणुग्रथनेन शीघ्रम् अहं गमिष्यामि यमस्य मूलम्
उपस्थिता सा मृदुसर्वगात्री शाखां गृहीत्वा च नगस्य तस्यास्तु रामं परिचिन्तयन्त्या रामानुजं स्वं च कुलं शुभाङ्ग्याः। तस्या विशोकानि तदा बहूनि धैर्यार्जितानि प्रवराणि लोके प्रादुर्निमित्तानि तदा बभूवुः पुरापि सिद्धान्युपलक्षितानि। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 28 सर्गः। जानकीकान्तस्मरणं जय जय राम राम।